वसुदेवसुतन्देवं तं सचाणोरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अथ राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि न सूयवे ज्ञानं विज्ञानरहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमदमुत्तमम् प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमोयम् अस्तद्धाना पुरुष धर्मस्यास्य परन्तप अप्राप्यमान्निवर्तन्ते मृत्युसंसारवर्त्मने मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः तदमत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतब्रह्मजभूतस्थो ममात्मा भूतभावनः यदा काजस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानेत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्थानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीन वदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मोघाजामोघकर्माणो मोघज्ञानाविचेतत राक्षसे माधुरें चैव प्रकृतिं मोहिनीं शिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः गञ्जनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यदन्तश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये
यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरघं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमेवाज्ञ अहमग्निरघं हुतम् पितामस्य जगतो माता दाता पितामह वेद्यं पवित्रमोङ्कार रक्षामयजुरेव च गतर्भर्ता प्रभु साक्षी निवासशरणं सुहृद प्रभव प्रलयस्तान निदानं बीजमव्ययम् तपाम्यमहं वर्षं निगृह्णामि सृजामि च अमृतं चैव मृत्युश्च सहसचाहमर्जुन त्रैविद्या मां सोमपापूत पाप यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमादाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिव्यदेव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्वयि धर्ममनुप्रपन्ना गतागतं कामकामालभन्ते अरण्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्वितो येऽपि मामेव कौन्तेय यजन्त्यमिति पूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामपि जानन्ति तत्त्वेनादश्च वन्ति ते यान्ति देवव्रता देवान् पितृन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्या यान्ति मद्यादिनोऽपि माम् पत्रं पुष्पं फलन्तोऽयं यो मे भक्त्या प्रयच्छते तदहं भक्त्युपरतम् अश्नामि प्रयदात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्सि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धने सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपेष्यसि समोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाग साधुरेव दमन्तव्य सम्यग् व्यवदितो हि स क्षिप्रं भवति धर्मात्मा स्वच्छान्तिं निगच्छति
कौन्तेय प्रतिजानी न मे भक्त प्रणश्यति माम हि पातव्यपाश्रित्य एपिस्युः पापयोनय श्रियो वैश्या सदा शूद्र ते पयान्ति पराङ्गतिम् किं पुनर्ब्राह्मणाः पुण्य भक्ता राजर्षयस्तथा अनित्यमधुकां लोकम् इमं प्राप्य भजस्व माम् मन्मना भवमद्भक्तो मद्यादे मन्नमस्कुरु मामे वैश्यति युक्त्वेवम् आत्मानं मत्परायणः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णाद्वैतसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम्।